अथ श्री हरिनाममालास्तोत्रम्। श्रीगणेशाय नमः। गोविन्दं गोकुलानन्दं गोपालं गोपीवल्लभं गोवर्धनोधरं धीरं तं वन्दे गोपतिप्रियं। नारायणं निराकारं नरवीरं नरोत्तमं नृसिंहं नागनाथं च तं वन्दे नरकान्तकं। पीताम्बरं पद्मनाभं पद्माक्षं पुरुषोत्तमं पवित्रं परमानन्दं तं वन्दे परमेश्वरं। राघवं रामचन्द्रं च रावणारिं रमापतिं राजीवलोचनं रामं तं वन्दे रघुनन्दनं। वामनं विश्वरूपं च वासुदेवं च विठ्ठलं विश्वेश्वरं विभुं व्यासं तं वन्दे वेदवल्लभं। दामोदरं दिव्यसिंहं दयालुं दीननायकं दैत्यारिं देवदेवेशं तं वन्दे देवकीसुतं। मुरारिं माधवं मत्स्यं मुकुन्दं मुष्टिमर्दनं मुञ्जकेशं महाबाहुं तं वन्दे मधुसूदनं। केशवं कमलाकान्तं कामेशं कौस्तुभप्रियं कौमोदकीधरं कृष्णं तं वन्दे कौरवान्तकं। भूधरं भुवनानन्दं भूतेशं भूतनायकं भावनैकं भुजङ्गेशं तं वन्दे भवनाशनं। जनार्दनं जगन्नाथं जगज्जाड्यविनाशकं जमदग्निं परं ज्योतिस्तं वन्दे जलसायिनं। चतुर्भुजं चिदानन्दं मल्लचाणूरमर्दनं चराचरगुरुं देवं तं वन्दे चक्रपाणिनं। श्रियः करं श्रियोनाथं श्रीधरं श्रीवरप्रदं श्रीवत्सलधरं सौम्यं तं वन्दे श्रीसुरेश्वरं। योगेश्वरं यज्ञपतिं यशोदानन्तदायकं यमुनाजलकल्लोकं तं वन्दे यदुनायकं। शालिग्रामशिलाशुद्धं शङ्खचक्रोपशोभितं सुरासुरैः सदा सेव्यं तं वन्दे साधुवल्लभं। त्रिविक्रमं तपोमूर्तिं त्रिविधघौघनाशनं त्रिस्थलं तीर्थराजेन्द्रं तं वन्दे तुलसीप्रियम्। अनन्तमादिपुरुषम् अच्युतं च वरप्रदम् आनन्दं च सदानन्दं तं वन्दे चाघनाशनं। लीलया धृतभूभारं लोकसत्त्वैकवन्दितं लोकेश्वरं च श्रीकान्तं तं वन्दे लक्ष्मणप्रियं। हरिं च हरिणाक्षं च हरिनाथं हरप्रियं हलायुधसहायं च तं वन्दे हनुमत्प्रियं। हरिनामकृतामाला पवित्रा पापनाशिनी बलिराजेन्द्रेण चोक्तक्ता कण्ठे धार्या प्रयत्नतः। अथ श्री नारायणाष्टकम्। वात्सल्यादभयप्रदानसमया दातिर्निर्वापणा दौदार्यादघशोषणादगणित श्रेयः पदप्रापणात्। सेव्यः श्रीपतिरेक एव जगताम् एते भवन् साक्षिणः। प्रह्लादश्च विभीषणश्च करिराट् पाञ्चाल्यहल्या ध्रुवः। प्रह्लादास्ति यदीश्वरो वद हरिः सर्वत्र मे दर्शय। स्तम्भे चैवमिति ब्रुवन्तमसुरं तत्राविरासीद्धरिः। वक्षस्तस्य विदारयन्निजनखै वत्सल्यमापादय। नार्तत्राणपरायणः स भगवान् नारायणो मे गतिः। श्रीरामात्र विभीषणो यमनघो रक्षो भयादागतः। सुग्रीवानय पालयेन मधुना पौलस्त्यमेवागतम्। इत्युक्त्वा भयमस्य सर्वविदिदं यो राघवो दत्तवान्। नार्तत्राणपरायणः स भगवान् नारायणो मे गतिः। नक्रग्रस्तपदं समुद्धतकरं ब्रह्मादयो भोसुराः। पाल्यन्तामिति दीनवाक्यकर्णं देवेष्वशक्तेषु यः। मा भौषिरीति यस्य नक्रहनने चक्रायुधः श्रीधरः। आर्तत्राणपरायणः स भगवान् नारायणो मे गतिः। भो कृष्णाच्युत भो कृपालय हरे भो पाण्डवानां सखे। क्वासि क्वासि सुयोधनापदहृतां भो रक्ष मातुराम्। इत्युक्तोक्षयवस्त्रसंभृततनुं यो पालय द्रौपदी। आर्तत्राणपरायणः स भगवान् नारायणो मे गतिः। यत्पादाब्जनखोदकं त्रिजगतां पापौघविध्वंसनं। यन्नामामृतपूरकं च पिबतां संसारसन्तारकं। पाषाणोऽपि यदङ्घ्रिपद्मरजसा शापान्मुनिर्मोचित। आर्तत्राणपरायणः स भगवान् नारायणो मे गतिः। पित्रा भ्रातरमुक्तमासनगतं चौतानपादिधृतो। दृष्ट्वा तत्सममाररुक्षुरुघृतो मात्रावमानं गतः। यं गत्वा शरणं यदाप तपसा हेमाद्रिसिंहासन। आर्तत्राणपरायणः स भगवान् नारायणो मे गतिः। आर्द्राविषष्णा शिथिलाश्च भीता घोरेषु च व्याधिषु वर्तमानः। सङ्कीर्त्यं नारायणशब्दमात्रं विमुक्तदुःखा सुखिनो भवन्ति। अथ श्री विष्णुपञ्जरस्तोत्रम्। हरिरुवाच। प्रवक्ष्याम्यधुना एतद्वैष्णवं पञ्जरं शुभं। नमो नमस्ते गोविन्द चक्रं गृह्य सुदर्शनं। प्राप्यां रक्षस्व मा विष्णो त्वामहं शरणं गतः। गदां कौमोदकीं गृह्ण पद्मनाभ नमोस्तते। याम्या रक्षस्व मा विष्णो त्वामहं शरणं गतः। हलमादाय सौनन्दे नमस्ते पुरुषोत्तमा। प्रतीच्यां रक्ष मा विष्णो त्वामहं शरणं गतः। मुसलं शातनं गृह्य पुण्डरीकाक्ष रक्ष माम्। उत्तरस्यां जगन्नाथ भवन्तं शरणं गतः। खड्गमादाय चर्माथ अस्त्रशस्त्रादिकं हरे। नमस्ते रक्ष रक्षोघ्न ईशान्यां शरणं गतः। पाञ्चजन्यं महाशङ्खमनुघोष्यं च पङ्कजम्। प्रगृह्य रक्ष मां विष्णो आग्नेयां रक्ष शूकर। चन्द्रसूर्यं समागृह्य खड्गं चान्द्रमसं तथा। नैऋत्यां मां च रक्षस्व दिव्यमूर्ते नृकेसरिन्। वैजयन्तीं सम्प्रगृह्य श्रीवत्सं कण्ठभूषणं। वायव्यां रक्ष मां देव हयग्रीव नमोऽस्तु ते। वैनतेयं समारुह्य त्वन्तरिक्षे जनार्दन। मां रक्षस्वाजित सदा नमस्तेऽस्त्वपराजित। विशालाक्षं समारुह्य रक्ष मां त्वं रसातले। अकूपार नमस्तुभ्यं महामीन नमोऽस्तु ते। करशीर्षाद्यङ्गुलीषु सत्यं त्वं बाहुपञ्जरं। कृत्वा रक्षस्व मां विष्णो नमस्ते पुरुषोत्तम। एकदुक्तं शङ्कराय वैष्णवं पञ्जरं महत्। पुरा रक्षार्थमीशान्यः कान्त्ययन्या वृषध्वज। नासायामास सायेन चामरान्महिषासुरं। दानवं रक्तबीजं च अन्याश्च सुरकण्टकान्। एतज्जपञ्जरो भक्त्या शत्रुन् विजयते सदा। श्रीगणेशाय नमः। गोविन्दं गोकुलानन्दं गोपालं गोपीवल्लभं। गोवर्धनोधरं धीरं तं वन्दे गोपतिप्रियं। नारायणं निराकारं नरवीरं नरोत्तमं। नृसिंहं नागनाथं च तं वन्दे नरकान्तकं। पीताम्बरं पद्मनाभं पद्माक्षं पुरुषोत्तमं। पवित्रं परमानन्दं तं वन्दे परमेश्वरं। राघवं रामचन्द्रं च रावणारिं रमापतिं। राजीवलोचनं रामं तं वन्दे रघुनन्दनं। वामनं विश्वरूपं च वासुदेवं च विठ्ठलं। विश्वेश्वरं विभुं व्यासं तं वन्दे वेदवल्लभं। दामोदरं दिव्यसिंहं दयालुं दीननायकं। दैत्यारिं देवदेवेशं तं वन्दे देवकीसुतं। मुरारिं माधवं मत्स्यं मुकुन्दं मुष्टिमर्दनं। मुञ्जकेशं महाबाहुं तं वन्दे मधुसूदनं। केशवं कमलाकान्तं कामेशं कौस्तुभप्रियं। कौमोदकीधरं कृष्णं तं वन्दे कौरवान्तकं। भूधरं भुवनानन्दं भूतेशं भूतनायकं। भावनैकं भुजङ्गेशं तं वन्दे भवनाशनं। जनार्दनं जगन्नाथं जगज्जाड्यविनाशकं। जमदग्निं परं ज्योतिस्तं वन्दे जलसायिनं। चतुर्भुजं चिदानन्दं मल्लचाणूरमर्दनं। चराचरगुरुं देवं तं वन्दे चक्रपाणिनं। श्रियः करं श्रियोनाथं श्रीधरं श्रीवरप्रदं। श्रीवत्सलधरं सौम्यं तं वन्दे श्रीसुरेश्वरं। योगेश्वरं यज्ञपतिं यशोदानन्तदायकं। यमुनाजलकल्लोकं तं वन्दे यदुनायकं। शालिग्रामशिलाशुद्धं शङ्खचक्रोपशोभितं सुरासुरैः सदा सेव्यं तं वन्दे साधुवल्लभं। त्रिविक्रमं तपोमूर्तिं त्रिविधघौघनाशनं त्रिस्थलं तीर्थराजेन्द्रं तं वन्दे तुलसीप्रियम्। अनन्तमादिपुरुषम् अच्युतं च वरप्रदम् आनन्दं च सदानन्दं तं वन्दे चाघनाशनं। लीलया धृतभूभारं लोकसत्त्वैकवन्दितं लोकेश्वरं च श्रीकान्तं तं वन्दे लक्ष्मणप्रियं। हरिं च हरिणाक्षं च हरिनाथं हरप्रियं हलायुधसहायं च तं वन्दे हनुमत्प्रियं। हरिनाम कृता माला पवित्रा पापनाशिनी बलिराजेन्द्रेण चोक्तक्ता कण्ठे धार्या प्रयत्नतः। वात्सल्यादभयप्रदानसमया दातिर्निर्वापणा दौदार्यादघशोषणादगणित श्रेयः पदप्रापणात्। सेव्यः श्रीपतिरेक एव जगताम् एते भवन् साक्षिणः प्रह्लादश्च विभीषणश्च करिराट् पाञ्चाल्यहल्या ध्रुवः। प्रह्लादास्ति यदीश्वरो वद हरिः सर्वत्र मे दर्शय स्तम्भे चैवमिति ब्रुवन्तमसुरं तत्राविरासीद्धरिः। वक्षस्तस्य विदारयन्निजनखै वत्सल्यमापादय नार्तत्राणपरायणः स भगवान् नारायणो मे गतिः। श्रीरामात्र विभीषणो यमनघो रक्षो भयादागतः सुग्रीवानय पालयेन मधुना पौलस्त्यमेवागतम्। इत्युक्त्वा भयमस्य सर्वविदिदं यो राघवो दत्तवान् नार्तत्राणपरायणः स भगवान् नारायणो मे गतिः। नक्रग्रस्तपदं समुद्धतकरं ब्रह्मादयो भोसुराः पाल्यन्तामिति दीनवाक्यकर्णं देवेष्वशक्तेषु यः। मा भौषिरीति यस्य नक्रहनने चक्रायुधः श्रीधरः आर्तत्राणपरायणः स भगवान् नारायणो मे गतिः। भो कृष्णाच्युत भो कृपालय हरे भो पाण्डवानां सखे क्वासि क्वासि सुयोधनापदहृतां भो रक्ष मातुराम्। इत्युक्तोक्षयवस्त्रसंभृततनुं यो पालय द्रौपदी आर्तत्राणपरायणः स भगवान् नारायणो मे गतिः। यत्पादाब्जनखोदकं त्रिजगतां पापौघविध्वंसनं यन्नामामृतपूरकं च पिबतां संसारसन्तारकं। पाषाणोऽपि यदङ्घ्रिपद्मरजसा शापान्मुनिर्मोचित आर्तत्राणपरायणः स भगवान् नारायणो मे गतिः। पित्रा भ्रातरमुक्तमासनगतं चौतानपादिधृतो दृष्ट्वा तत्सममाररुक्षुरुघृतो मात्रावमानं गतः। यं गत्वा शरणं यदाप तपसा हेमाद्रिसिंहासन आर्तत्राणपरायणः स भगवान्। नारायणो मे गतिः। आर्द्राविषष्णा शिथिलाश्च भीता घोरेषु च व्याधिषु वर्तमानः। संकीर्त्यं नारायणशब्दमात्रं विमुक्तदुःखा सुखिनो भवन्ति। हरिरुवाच प्रवक्ष्याम्यधुना एतद्वैष्णवं पञ्जरं शुभं। नमो नमस्ते गोविन्द चक्रं गृह्य सुदर्शनं। प्राप्यां रक्षस्व मा विष्णो त्वामहं शरणं गतः। गदां कौमोदकीं गृह्ण पद्मनाभ नमोस्तते। याम्या रक्षस्व मा विष्णो त्वामहं शरणं गतः। हलमादाय सौनन्दे नमस्ते पुरुषोत्तमा। प्रतीच्यां रक्ष मा विष्णो त्वामहं शरणं गतः। मुसलं शातनं गृह्य पुण्डरीकाक्ष रक्ष माम्। उत्तरस्यां जगन्नाथ भवन्तं शरणं गतः। खड्गमादाय चर्माथ अस्त्रशस्त्रादिकं हरे। नमस्ते रक्ष रक्षोघ्न ईशान्यां शरणं गतः। पाञ्चजन्यं महाशङ्ख मनुघोष्यं च पङ्कजं। प्रगृह्य रक्ष मां विष्णो आग्नेयां रक्ष शूकर। चन्द्रसूर्यं समागृह्य खड्गं चान्द्रमसं तथा। नैऋत्यां मा च रक्षस्व दिव्यमूर्ते नृकेसरिन्। वैजयन्तीं सम्प्रगृह्य श्रीवत्सं कण्ठभूषणं। वायव्यां रक्ष मा देव हयग्रीव नमोऽस्तु ते। वैनतेयं समारुह्य त्वन्तरिक्षे जनार्दन। मां रक्षस्वाजित सदा नमस्तेऽस्त्वपराजित। विशालाक्षं समारुह्य रक्ष मां त्वं रसातले। अकूपार नमस्तुभ्यं महामीन नमोऽस्तु ते। करशीर्षाद्यङ्गुलीषु सत्यं त्वं बाहुपञ्जरं। कृत्वा रक्षस्व मां विष्णो नमस्ते पुरुषोत्तम। एकदुक्तं शङ्कराय वैष्णवं पञ्जरं महत्। पुरा रक्षार्थमीशान्यः कान्त्ययन्या वृषध्वज। नासायामास सायेन चामरान्महिषासुरं। दानवं रक्तबीजं च अन्याश्च सुरकण्टकान्। एतज्जपञ्जरो भक्त्या शत्रुन् विजयते सदा। श्रीगणेशाय नमः। गोविन्दं गोकुलानन्दं गोपालं गोपीवल्लभं। गोवर्धनोधरं धीरं तं वन्दे गोपतिप्रियं। नारायणं निराकारं नरवीरं नरोत्तमं। नृसिंहं नागनाथं च तं वन्दे नरकान्तकं। पीताम्बरं पद्मनाभं पद्माक्षं पुरुषोत्तमं। पवित्रं परमानन्दं तं वन्दे परमेश्वरं। राघवं रामचन्द्रं च रावणारिं रमापतिं। राजीवलोचनं रामं तं वन्दे रघुनन्दनं। वामनं विश्वरूपं च वासुदेवं च विठ्ठलं। विश्वेश्वरं विभुं व्यासं तं वन्दे वेदवल्लभं। दामोदरं दिव्यसिंहं दयालुं दीननायकं। दैत्यारिं देवदेवेशं तं वन्दे देवकीसुतं। मुरारिं माधवं मत्स्यं मुकुन्दं मुष्टिमर्दनं मुञ्जकेशं महाबाहुं तं वन्दे मधुसूदनं। केशवं कमलाकान्तं कामेशं कौस्तुभप्रियं कौमोदकीधरं कृष्णं तं वन्दे कौरवान्तकं। भूधरं भुवनानन्दं भूतेशं भूतनायकं भावनैकं भुजङ्गेशं तं वन्दे भवनाशनं। जनार्दनं जगन्नाथं जगज्जाड्यविनाशकं जमदग्निं परं ज्योतिस्तं वन्दे जलसायिनं। चतुर्भुजं चिदानन्दं मल्लचाणूरमर्दनं चराचरगुरुं देवं तं वन्दे चक्रपाणिनं। श्रियः करं श्रियोनाथं श्रीधरं श्रीवरप्रदं श्रीवत्सलधरं सौम्यं तं वन्दे श्रीसुरेश्वरं। योगेश्वरं यज्ञपतिं यशोदानन्तदायकं यमुनाजलकल्लोकं तं वन्दे यदुनायकं। शालिग्रामशिलाशुद्धं शङ्खचक्रोपशोभितं सुरासुरैः सदा सेव्यं तं वन्दे साधुवल्लभं। त्रिविक्रमं तपोमूर्तिं त्रिविधघोघनाशनं त्रिस्थलं तीर्थराजेन्द्रं तं वन्दे तुलसीप्रियम्। अनन्तमादिपुरुषम् अच्युतं च वरप्रदम् आनन्दं च सदानन्दं तं वन्दे चाघनाशनं। लीलया धृतभूभारं लोकसत्त्वैकवन्दितं लोकेश्वरं च श्रीकान्तं तं वन्दे लक्ष्मणप्रियं। हरिं च हरिणाक्षं च हरिनाथं हरप्रियं हलायुधसहायं च तं वन्दे हनुमत्प्रियं। हरिनाम कृता माला पवित्रा पापनाशिनी बलिराजेन्द्रेण चोक्तक्ता कण्ठे धार्या प्रयत्नतः। वात्सल्यादभयप्रदानसमया दातिर्निर्वापणा दौदार्यादघशोषणादगणित श्रेयः पदप्रापणात्। सेव्यः श्रीपतिरेक एव जगताम् एते भवन् साक्षिणः प्रह्लादश्च विभीषणश्च करिराट् पाञ्चाल्यहल्या ध्रुवः। प्रह्लादास्ति यदीश्वरो वद हरिः सर्वत्र मे दर्शय स्तम्भे चैव मिति ब्रुवन्तमसुरं तत्राविरासीद्धरिः। वक्षस्तस्य विदारयन्निजनखै वत्सल्यमापादय नार्तत्राणपरायणः स भगवान् नारायणो मे गतिः। श्रीरामात्र विभीषणो यमनघो रक्षो भयादागतः सुग्रीवानय पालयेन मधुना पौलस्त्यमेवागतम्। इत्युक्त्वा भयमस्य सर्वविदिदं यो राघवो दत्तवान् नार्तत्राणपरायणः स भगवान् नारायणो मे गतिः। नक्रग्रस्तपदं समुद्धतकरं ब्रह्मादयो भोसुराः पाल्यन्तामिति दीनवाक्यकरिणं देवेष्वशक्तेषु यः। मा भौषिरीति यस्य नक्रहनने चक्रायुधः श्रीधरः। आर्तत्राणपरायणः स भगवान् नारायणो मे गतिः। भो कृष्णाच्युत भो कृपालय हरे भो पाण्डवानां सखे। क्वासि क्वासि सुयोधनापदहृतां भो रक्ष मातुराम्। इत्युक्तोक्षयवस्त्रसंभृततनुं योपालय द्रौपदी। आर्तत्राणपरायणः स भगवान् नारायणो मे गतिः। यत्पादाब्जनखोदकं त्रिजगतां पापौघविध्वंसनं यन्नामामृतपूरकं च पिबतां संसारसन्तारकं। पाषाणोऽपि यदङ्घ्रिपद्मरजसा शापान्मुनिर्मोचित। आर्तत्राणपरायणः स भगवान् नारायणो मे गतिः। पित्रा भ्रातरमुक्तमासनगतं चौतानपादिधृतो दृष्ट्वा तत्सममाररुक्षुरुघृतो मात्रावमानं गतः। यं गत्वा शरणं यदाप तपसा हेमाद्रिसिंहासन। आर्तत्राणपरायणः स भगवान् नारायणो मे गतिः। आर्द्राविषष्णा शिथिलाश्च भीता घोरेषु च व्याधिषु वर्तमानः। सङ्कीर्त्यं नारायणशब्दमात्रं विमुक्तदुःखा सुखिनो भवन्ति। हरिरुवाच प्रवक्ष्याम्यधुना एतद्वैष्णवं पञ्जरं शुभं। नमो नमस्ते गोविन्द चक्रं गृह्य सुदर्शनं। प्राप्यां रक्षस्व मा विष्णो त्वामहं शरणं गतः। गदां कौमोदकीं गृह्ण पद्मनाभ नमोस्तते। याम्या रक्षस्व मा विष्णो त्वामहं शरणं गतः। हलमादाय सौनन्दे नमस्ते पुरुषोत्तमा। प्रतीच्यां रक्ष मा विष्णो त्वामहं शरणं गतः। मुसलं शातनं गृह्य पुण्डरीकाक्ष रक्ष माम्। उत्तरस्यां जगन्नाथ भवन्तं शरणं गतः। खड्गमादाय चर्माथ अस्त्रशस्त्रादिकं हरे। नमस्ते रक्ष रक्षोघ्न ईशान्यां शरणं गतः। पाञ्चजन्यं महाशङ्ख मनुघोष्यं च पङ्कजं। प्रगृह्य रक्ष मां विष्णो आग्नेयां रक्ष शूकर। चन्द्रसूर्यं समागृह्य खड्गं चान्द्रमसं तथा। नैऋत्यां मा च रक्षस्व दिव्यमूर्ते नृकेसरिन्। वैजयन्तीं सम्प्रगृह्य श्रीवत्सं कण्ठभूषणं। वायव्यां रक्ष मा देव हयग्रीव नमोऽस्तु ते। वैनतेयं समारुह्य त्वन्तरिक्षे जनार्दन। मां रक्षस्वाजित सदा नमस्तेऽस्त्वपराजित। विशालाक्षं समारुह्य रक्ष मां त्वं रसातले। अकूपार नमस्तुभ्यं महामीन नमोऽस्तु ते। करशीर्षाद्यङ्गुलीषु सत्यं त्वं बाहुपञ्जरं। कृत्वा रक्षस्व मां विष्णो नमस्ते पुरुषोत्तम। एकदुक्तं शङ्कराय वैष्णवं पञ्जरं महत्। पुरा रक्षार्थमीशान्यः कान्त्ययन्या वृषध्वज नासायामास सायेन चामरान्महिषासुरं दानवं रक्तबीजं च अन्याश्च सुरकण्टकान्। एतज्जपञ्जरो भक्त्या शत्रुन् विजयते सदा। श्रीगणेशाय नमः। गोविन्दं गोकुलानन्दं गोपालं गोपीवल्लभं गोवर्धनोधरं धीरं तं वन्दे गोपतिप्रियं। नारायणं निराकारं नरवीरं नरोत्तमं नृसिंहं नागनाथं च तं वन्दे नरकान्तकं। पीताम्बरं पद्मनाभं पद्माक्षं पुरुषोत्तमं पवित्रं परमानन्दं तं वन्दे परमेश्वरं। राघवं रामचन्द्रं च रावणारिं रमापतिं राजीवलोचनं रामं तं वन्दे रघुनन्दनं। वामनं विश्वरूपं च वासुदेवं च विठ्ठलं विश्वेश्वरं विभुं व्यासं तं वन्दे वेदवल्लभं। दामोदरं दिव्यसिंहं दयालुं दीननायकं दैत्यारिं देवदेवेशं तं वन्दे देवकीसुतं। मुरारिं माधवं मत्स्यं मुकुन्दं मुष्टिमर्दनं मुञ्जकेशं महाबाहुं तं वन्दे मधुसूदनं। केशवं कमलाकान्तं कामेशं कौस्तुभप्रियं कौमोदकीधरं कृष्णं तं वन्दे कौरवान्तकं। भूधरं भुवनानन्दं भूतेशं भूतनायकं भावनैकं भुजङ्गेशं तं वन्दे भवनाशनं। जनार्दनं जगन्नाथं जगज्जाड्यविनाशकं जमदग्निं परं ज्योतिस्तं वन्दे जलसायिनं। चतुर्भुजं चिदानन्दं मल्लचाणूरमर्दनं चराचरगुरुं देवं तं वन्दे चक्रपाणिनं। श्रियः करं श्रियोनाथं श्रीधरं श्रीवरप्रदं श्रीवत्सलधरं सौम्यं तं वन्दे श्रीसुरेश्वरं। योगेश्वरं यज्ञपतिं यशोदानन्तदायकं यमुनाजलकल्लोकं तं वन्दे यदुनायकं। शालिग्रामशिलाशुद्धं शङ्खचक्रोपशोभितं सुरासुरैः सदा सेव्यं तं वन्दे साधुवल्लभं। त्रिविक्रमं तपोमूर्तिं त्रिविधघौघनाशनं त्रिस्थलं तीर्थराजेन्द्रं तं वन्दे तुलसीप्रियम्। अनन्तमादिपुरुषम् अच्युतं च वरप्रदम् आनन्दं च सदानन्दं तं वन्दे चाघनाशनं। लीलया धृतभूभारं लोकसत्त्वैकवन्दितं लोकेश्वरं च श्रीकान्तं तं वन्दे लक्ष्मणप्रियं। हरिं च हरिणाक्षं च हरिनाथं हरप्रियं हलायुधसहायं च तं वन्दे हनुमत्प्रियं। हरिनाम कृतामाला पवित्रा पापनाशिनी बलिराजेन्द्रेण चोक्तक्ता कण्ठे धार्या प्रयत्नतः। वात्सल्यादभयप्रदानसमया दातिर्निर्वापणा दौदार्यादघशोषणादगणित श्रेयः पदप्रापणात्। सेव्यः श्रीपतिरेक एव जगताम् एते भवन् साक्षिणः। प्रह्लादश्च विभीषणश्च करिराट् पाञ्चाल्यहल्या ध्रुवः। प्रह्लादास्ति यदीश्वरो वद हरिः सर्वत्र मे दर्शय। स्तम्भे चैव मिति ब्रुवन्तमसुरं तत्राविरासीद्धरिः। वक्षस्तस्य विदारयन्निजनखै वत्सल्यमापादयत्। नार्तत्राणपरायणः स भगवान् नारायणो मे गतिः। श्रीरामात्र विभीषणो यमनघो रक्षो भयादागतः। सुग्रीवानय पालयेन मधुना पौलस्त्यमेवागतम्। इत्युक्त्वा भयमस्य सर्वविदिदं यो राघवो दत्तवान्। नार्तत्राणपरायणः स भगवान् नारायणो मे गतिः। नक्रग्रस्तपदं समुद्धतकरं ब्रह्मादयो भोसुराः। पाल्यन्तामिति दीनवाक्यकरिणं देवेष्वशक्तेषु यः। मा भौषिरीति यस्य नक्रहनने चक्रायुधः श्रीधरः। आर्तत्राणपरायणः स भगवान् नारायणो मे गतिः। भो कृष्णाच्युत भो कृपालय हरे भो पाण्डवानां सखे। क्वासि क्वासि सुयोधनापदहृतां भो रक्ष मातुराम्। इत्युक्तोक्षयवस्त्रसंभृततनुं यो पालय द्रौपदी। आर्तत्राणपरायणः स भगवान् नारायणो मे गतिः। यत्पादाब्जनखोदकं त्रिजगतां पापौघविध्वंसनं। यन्नामामृतपूरकं च पिबतां संसारसन्तारकं। पाषाणोऽपि यदङ्घ्रिपद्मरजसा शापान्मुनिर्मोचित। आर्तत्राणपरायणः स भगवान् नारायणो मे गतिः। पित्रा भ्रातरमुक्तमासनगतं चौतानपादिधृतो। दृष्ट्वा तत्सममाररुक्षुरुघृतो मात्रावमानं गतः। यं गत्वा शरणं यदाप तपसा हेमाद्रिसिंहासन। आर्तत्राणपरायणः स भगवान् नारायणो मे गतिः। आर्त्राविशष्णा शिथिलाश्च भीता घोरेषु च व्याधिषु वर्तमानः। सङ्कीर्त्यं नारायणशब्दमात्रं विमुक्तदुःखा सुखिनो भवन्ति। हरिरुवाच प्रवक्ष्याम्यधुना एतद्वैष्णवं पञ्जरं शुभं। नमो नमस्ते गोविन्द चक्रं गृह्य सुदर्शनं। प्राप्यां रक्षस्व मा विष्णो त्वामहं शरणं गतः। गदां कौमोदकीं गृह्ण पद्मनाभ नमोस्तते। याम्या रक्षस्व मा विष्णो त्वामहं शरणं गतः। हलमादाय सौनन्दे नमस्ते पुरुषोत्तम। प्रतीच्यां रक्ष मा विष्णो त्वामहं शरणं गतः। मुसलं शातनं गृह्य पुण्डरीकाक्ष रक्ष माम्। उत्तरस्यां जगन्नाथ भवन्तं शरणं गतः। खड्गमादाय चर्माथ अस्त्रशस्त्रादिकं हरे। नमस्ते रक्ष रक्षोघ्न ईशान्यां शरणं गतः। पाञ्चजन्यं महाशङ्ख मनुघोषं च पङ्कजं प्रगृह्य रक्ष मां विष्णो आग्नेयां रक्ष शूकर। चन्द्रसूर्यं समागृह्य खड्गं चान्द्रमसं तथा नैऋत्यां मा च रक्षस्व दिव्यमूर्ते नृकेसरिन्। वैजयन्तीं सम्प्रगृह्य श्रीवत्सं कण्ठभूषणं वायव्यां रक्ष मा देव हयग्रीव नमोऽस्तु ते। वैनतेयं समारुह्य त्वन्तरिक्षे जनार्दन मां रक्षस्वाजित सदा नमस्तेऽस्त्वपराजित। विशालाक्षं समारुह्य रक्ष मां त्वं रसातले। अकूपार नमस्तुभ्यं महामीन नमोऽस्तु ते। करशीर्षाद्यङ्गुलीषु सत्यं त्वं बाहुपञ्जरं कृत्वा रक्षस्व मां विष्णो नमस्ते पुरुषोत्तम। एकदुक्तं शङ्कराय वैष्णवं पञ्जरं महत् पुरा रक्षार्थमीशान्यः कान्त्ययन्या वृषध्वज। नासायामास सायेन चामरान्महिषासुरं दानवं रक्तबीजं च अन्याश्च सुरकण्टकान्। एतज्जपञ्जरो भक्त्या शत्रुन् विजयते सदा। श्रीगणेशाय नमः। गोविन्दं गोकुलानन्दं गोपालं गोपीवल्लभं गोवर्धनोधरं धीरं तं वन्दे गोपतिप्रियं। नारायणं निराकारं नरवीरं नरोत्तमं नृसिंहं नागनाथं च तं वन्दे नरकान्तकं। पीताम्बरं पद्मनाभं पद्माक्षं पुरुषोत्तमं पवित्रं परमानन्दं तं वन्दे परमेश्वरं। राघवं रामचन्द्रं च रावणारिं रमापतिं राजीवलोचनं रामं तं वन्दे रघुनन्दनं। वामनं विश्वरूपं च वासुदेवं च विठ्ठलं विश्वेश्वरं विभुं व्यासं तं वन्दे वेदवल्लभं। दामोदरं दिव्यसिंहं दयालुं दीननायकं दैत्यारिं देवदेवेशं तं वन्दे देवकीसुतं। मुरारिं माधवं मत्स्यं मुकुन्दं मुष्टिमर्दनं मुञ्जकेशं महाबाहुं तं वन्दे मधुसूदनं। केशवं कमलाकान्तं कामेशं कौस्तुभप्रियं कौमोदकीधरं कृष्णं तं वन्दे कौरवान्तकं। भूधरं भुवनानन्दं भूतेशं भूतनायकं भावनैकं भुजङ्गेशं तं वन्दे भवनाशनं। जनार्दनं जगन्नाथं जगज्जाड्यविनाशकं जमदग्निं परं ज्योतिस्तं वन्दे जलसायिनं। चतुर्भुजं चिदानन्दं मल्लचाणूरमर्दनं चराचरगुरुं देवं तं वन्दे चक्रपाणिनं। श्रियः करं श्रियोनाथं श्रीधरं श्रीवरप्रदं श्रीवत्सलधरं सौम्यं तं वन्दे श्रीसुरेश्वरं। योगेश्वरं यज्ञपतिं यशोदानन्तदायकं यमुनाजलकल्लोकं तं वन्दे यदुनायकं। शालिग्रामशिलाशुद्धं शङ्खचक्रोपशोभितं सुरासुरैः सदा सेव्यं तं वन्दे साधुवल्लभं। त्रिविक्रमं तपोमूर्तिं त्रिविधघौघनाशनं त्रिस्थलं तीर्थराजेन्द्रं तं वन्दे तुलसीप्रियम्। अनन्तमादिपुरुषम् अच्युतं च वरप्रदम् आनन्दं च सदानन्दं तं वन्दे चाघनाशनं। लीलया धृतभूभारं लोकसत्त्वैकवन्दितं लोकेश्वरं च श्रीकान्तं तं वन्दे लक्ष्मणप्रियं। हरिं च हरिणाक्षं च हरिनाथं हरप्रियं हलायुधसहायं च तं वन्दे हनुमत्प्रियं। हरिनामकृतामाला पवित्रा पापनाशिनी बलिराजेन्द्रेण चोक्तक्ता कण्ठे धार्या प्रयत्नतः। वात्सल्यादभयप्रदानसमया दातिर्निर्वापणा दौदार्यादघशोषणादगणित श्रेयः पदप्रापणात्। सेव्यः श्रीपतिरेक एव जगताम् एते भवन् साक्षिणः प्रह्लादश्च विभीषणश्च करिराट् पाञ्चाल्यहल्या ध्रुवः। प्रह्लादास्ति यदीश्वरो वद हरिः सर्वत्र मे दर्शय स्तम्भे चैवमिति ब्रुवन्तमसुरं तत्राविरासीद्धरिः। वक्षस्तस्य विदारयन्निजनखै वत्सल्यमापादय नार्तत्राणपरायणः स भगवान् नारायणो मे गतिः। श्रीरामात्र विभीषणो यमनघो रक्षो भयादागतः सुग्रीवानय पालयेन मधुना पौलस्त्यमेवागतम्। इत्युक्त्वा भयमस्य सर्वविदिदं यो राघवो दत्तवान् नार्तत्राणपरायणः स भगवान् नारायणो मे गतिः। नक्रग्रस्तपदं समुद्धतकरं ब्रह्मादयो भोसुराः पाल्यन्तामिति दीनवाक्यकर्णं देवेष्वशक्तेषु यः। मा भौषिरीति यस्य नक्रहनने चक्रायुधः श्रीधरः आर्तत्राणपरायणः स भगवान् नारायणो मे गतिः। भो कृष्णाच्युत भो कृपालय हरे भो पाण्डवानां सखे क्वासि क्वासि सुयोधनापदहृतां भो रक्ष मातुराम्। इत्युक्तोक्षयवस्त्रसंभृततनुं योपालय द्रौपदी आर्तत्राणपरायणः स भगवान् नारायणो मे गतिः। यत्पादाब्जनखोदकं त्रिजगतां पापौघविध्वंसनं यन्नामामृतपूरकं च पिबतां संसारसन्तारकं। पाषाणोऽपि यदङ्घ्रिपद्मरजसा शापान्मुनिर्मोचित आर्तत्राणपरायणः स भगवान् नारायणो मे गतिः। पित्रा भ्रातरमुक्तमासनगतं चौतानपादिधृतो दृष्ट्वा तत्सममाररुक्षुरुघृतो मात्रावमानं गतः। यं गत्वा शरणं यदाप तपसा हेमाद्रिसिंहासन आर्तत्राणपरायणः स भगवान् नारायणो मे गतिः। आर्त्राविशष्णा शिथिलाश्च भीता घोरेषु च व्याधिषु वर्तमानः संकीर्त्यं नारायणशब्दमात्रं विमुक्तदुःखा सुखिनो भवन्ति। हरिरुवाच प्रवक्ष्याम्यधुना एतद्वैष्णवं पञ्जरं शुभं नमो नमस्ते गोविन्द चक्रं गृह्य सुदर्शनं प्राप्यां रक्षस्व मा विष्णो त्वामहं शरणं गतः। गदां कौमोदकीं गृह्ण पद्मनाभ नमोस्तते याम्या रक्षस्व मा विष्णो त्वामहं शरणं गतः। हलमादाय सौनन्दे नमस्ते पुरुषोत्तमा प्रतीच्यां रक्ष मा विष्णो त्वामहं शरणं गतः। मुसलं शातनं गृह्य पुण्डरीकाक्ष रक्ष माम् उत्तरस्यां जगन्नाथ भवन्तं शरणं गतः। खड्गमादाय चर्माथ अस्त्रशस्त्रादिकं हरे नमस्ते रक्ष रक्षोघ्न ईशान्यां शरणं गतः। पाञ्चजन्यं महाशङ्ख मनुघोष्यं च पङ्कजं प्रगृह्य रक्ष मां विष्णो आग्नेयां रक्ष शूकर। चन्द्रसूर्यं समागृह्य खड्गं चान्द्रमसं तथा नैऋत्यां मा च रक्षस्व दिव्यमूर्ते नृकेसरिन्। वैजयन्तीं सम्प्रगृह्य श्रीवत्सं कण्ठभूषणं वायव्यां रक्ष मा देव हयग्रीव नमोऽस्तु ते। वैनतेयं समारुह्य त्वन्तरिक्षे जनार्दन मां रक्षस्वाजित सदा नमस्तेऽस्त्वपराजित। विशालाक्षं समारुह्य रक्ष मां त्वं रसातले अकूपार नमस्तुभ्यं महामीन नमोऽस्तु ते। करशीर्षाद्यङ्गुलीषु सत्यं त्वं बाहुपञ्जरं कृत्वा रक्षस्व मां विष्णो नमस्ते पुरुषोत्तम। एकदुक्तं शङ्कराय वैष्णवं पञ्जरं महत् पुरा रक्षार्थमीशान्यः कान्त्ययन्या वृषध्वज नासायामास सायेन चामरान्महिषासुरं दानवं रक्तबीजं च अन्याश्च सुरकण्टकान्। एतज्जपञ्जरो भक्त्या शत्रुन् विजयते सदा। श्रीगणेशाय नमः। गोविन्दं गोकुलानन्दं गोपालं गोपीवल्लभं गोवर्धनोधरं धीरं तं वन्दे गोपतिप्रियं। नारायणं निराकारं नरवीरं नरोत्तमं नृसिंहं नागनाथं च तं वन्दे नरकान्तकं। पीताम्बरं पद्मनाभं पद्माक्षं पुरुषोत्तमं पवित्रं परमानन्दं तं वन्दे परमेश्वरं। राघवं रामचन्द्रं च रावणारिं रमापतिं राजीवलोचनं रामं तं वन्दे रघुनन्दनं। वामनं विश्वरूपं च वासुदेवं च विठ्ठलं विश्वेश्वरं विभुं व्यासं। तं वन्दे वेदवल्लभं। दामोदरं दिव्यसिंहं दयालुं दीननायकं दैत्यारिं देवदेवेशं तं वन्दे देवकीसुतं। मुरारिं माधवं मत्स्यं मुकुन्दं मुष्टिमर्दनं मुञ्जकेशं महाबाहुं तं वन्दे मधुसूदनं। केशवं कमलाकान्तं कामेशं कौस्तुभप्रियं कौमोदकीधरं कृष्णं तं वन्दे कौरवान्तकं। भूधरं भुवनानन्दं भूतेशं भूतनायकं भावनैकं भुजङ्गेशं तं वन्दे भवनाशनं। जनार्दनं जगन्नाथं जगज्जाड्यविनाशकं जमदग्निं परं ज्योतिस्तं वन्दे जलसायिनं। चतुर्भुजं चिदानन्दं मल्लचाणूरमर्दनं चराचरगुरुं देवं तं वन्दे चक्रपाणिनं। श्रियः करं श्रियोनाथं श्रीधरं श्रीवरप्रदं श्रीवत्सलधरं सौम्यं तं वन्दे श्रीसुरेश्वरं। योगेश्वरं यज्ञपतिं यशोदानन्तदायकं यमुनाजलकल्लोकं तं वन्दे यदुनायकं। शालिग्रामशिलाशुद्धं शङ्खचक्रोपशोभितं सुरासुरैः सदा सेव्यं तं वन्दे साधुवल्लभं। त्रिविक्रमं तपोमूर्तिं त्रिविधघोघनाशनं त्रिस्थलं तीर्थराजेन्द्रं तं वन्दे तुलसीप्रियम्। अनन्तमादिपुरुषम् अच्युतं च वरप्रदम् आनन्दं च सदानन्दं तं वन्दे चाघनाशनं। लीलया धृतभूभारं लोकसत्त्वैकवन्दितं लोकेश्वरं च श्रीकान्तं तं वन्दे लक्ष्मणप्रियं। हरिं च हरिणाक्षं च हरिनाथं हरप्रियं हलायुधसहायं च तं वन्दे हनुमत्प्रियं। हरिनाम कृता माला पवित्रा पापनाशिनी बलिराजेन्द्रेण चोक्तक्ता कण्ठे धार्या प्रयत्नतः। वात्सल्यादभयप्रदानसमया दातिर्निर्वापणा दौदार्यादघशोषणादगणित श्रेयः पदप्रापणात्। सेव्यः श्रीपतिरेक एव जगताम् एते भवन् साक्षिणः प्रह्लादश्च विभीषणश्च करिराट् पाञ्चाल्यहल्या ध्रुवः। प्रह्लादास्ति यदीश्वरो वद हरिः सर्वत्र मे दर्शय स्तम्भे चैव मिति ब्रुवन्तमसुरं तत्राविरासीद्धरिः। वक्षस्तस्य विदारयन्निजनखै वत्सल्यमापादयत् नार्तत्राणपरायणः स भगवान् नारायणो मे गतिः। श्रीरामात्र विभीषणो यमनघो रक्षो भयादागतः सुग्रीवानय पालयेन मधुना पौलस्त्यमेवागतम्। इत्युक्त्वा भयमस्य सर्वविदिदं यो राघवो दत्तवान् नार्तत्राणपरायणः स भगवान् नारायणो मे गतिः। नक्रग्रस्तपदं समुद्धतकरं ब्रह्मादयो भोसुराः। पाल्यन्तामिति दीनवाक्यकर्णं देवेष्वशक्तेषु यः। मा भौषिरीति यस्य नक्रहनने चक्रायुधः श्रीधरः। आर्तत्राणपरायणः स भगवान् नारायणो मे गतिः। भो कृष्णाच्युत भो कृपालय हरे भो पाण्डवानां सखे। क्वासि क्वासि सुयोधनापदहृतां भो रक्ष मातुराम्। इत्युक्तोक्षयवस्त्रसंभृततनुं योपालय द्रौपदी। आर्तत्राणपरायणः स भगवान् नारायणो मे गतिः। यत्पादाब्जनखोदकं त्रिजगतां पापौघविध्वंसनं यन्नामामृतपूरकं च पिबतां संसारसन्तारकम्। पाषाणोऽपि यदङ्घ्रिपद्मरजसा शापान्मुनिर्मोचित। आर्तत्राणपरायणः स भगवान् नारायणो मे गतिः। पित्रा भ्रातरमुक्तमासनगतं चौतानपादिधृतो दृष्ट्वा तत्सममाररुक्षुरुघृतो मात्रावमानं गतः। यं गत्वा शरणं यदाप तपसा हेमाद्रिसिंहासन। आर्तत्राणपरायणः स भगवान् नारायणो मे गतिः। आर्त्राविशष्णा शिथिलाश्च भीता घोरेषु च व्याधिषु वर्तमानः। सङ्कीर्त्यं नारायणशब्दमात्रं विमुक्तदुःखा सुखिनो भवन्ति। हरिरुवाच। प्रवक्ष्याम्यधुना एतद्वैष्णवं पञ्जरं शुभं। नमो नमस्ते गोविन्द चक्रं गृह्य सुदर्शनं। प्राप्यां रक्षस्व मा विष्णो त्वामहं शरणं गतः। गदां कौमोदकीं गृह्ण पद्मनाभ नमोस्तते। याम्या रक्षस्व मा विष्णो त्वामहं शरणं गतः। हलमादाय सौनन्दे नमस्ते पुरुषोत्तमा। प्रतीच्यां रक्ष मा विष्णो त्वामहं शरणं गतः। मुसलं शातनं गृह्य पुण्डरीकाक्ष रक्ष माम्। उत्तरस्यां जगन्नाथ भवन्तं शरणं गतः। खड्गमादाय चर्माथ अस्त्रशस्त्रादिकं हरे। नमस्ते रक्ष रक्षोघ्न ईशान्यां शरणं गतः। पाञ्चजन्यं महाशङ्ख मनुघोषं च पङ्कजं। प्रगृह्य रक्ष मां विष्णो आग्नेयां रक्ष शूकर। चन्द्रसूर्यं समागृह्य खड्गं चान्द्रमसं तथा। नैऋत्यां मा च रक्षस्व दिव्यमूर्ते नृकेसरिन्। वैजयन्तीं सम्प्रगृह्य श्रीवत्सं कण्ठभूषणं। वायव्यां रक्ष मा देव हयग्रीव नमोऽस्तु ते। वैनतेयं समारुह्य त्वन्तरिक्षे जनार्दन। मां रक्षस्वाजित सदा नमस्तेऽस्त्वपराजित। विशालाक्षं समारुह्य रक्ष मां त्वं रसातले। अकूपार नमस्तुभ्यं महामीन नमोऽस्तु ते। करशीर्षाद्यङ्गुलीषु सत्यं त्वं बाहुपञ्जरं। कृत्वा रक्षस्व मां विष्णो नमस्ते पुरुषोत्तम। एकदुक्तं शङ्कराय वैष्णवं पञ्जरं महत्। पुरा रक्षार्थमीशान्यः कान्त्ययन्या वृषध्वज नासायामास सायेन चामरान्महिषासुरं दानवं रक्तबीजं च अन्याश्च सुरकण्टकान्। एतज्जपञ्जरो भक्त्या शत्रुन् विजयते सदा। श्रीगणेशाय नमः। गोविन्दं गोकुलानन्दं गोपालं गोपीवल्लभं गोवर्धनोधरं धीरं तं वन्दे गोपतिप्रियं। नारायणं निराकारं नरवीरं नरोत्तमं नृसिंहं नागनाथं च तं वन्दे नरकान्तकं। पीताम्बरं पद्मनाभं पद्माक्षं पुरुषोत्तमं पवित्रं परमानन्दं तं वन्दे परमेश्वरं। राघवं रामचन्द्रं च रावणारिं रमापतिं राजीवलोचनं रामं तं वन्दे रघुनन्दनं। वामनं विश्वरूपं च वासुदेवं च विठ्ठलं विश्वेश्वरं विभुं व्यासं तं वन्दे वेदवल्लभं। दामोदरं दिव्यसिंहं दयालुं दीननायकं दैत्यारिं देवदेवेशं तं वन्दे देवकीसुतं। मुरारिं माधवं मत्स्यं मुकुन्दं मुष्टिमर्दनं मुञ्जकेशं महाबाहुं तं वन्दे मधुसूदनं। केशवं कमलाकान्तं कामेशं कौस्तुभप्रियं कौमोदकीधरं कृष्णं तं वन्दे कौरवान्तकं। भूधरं भुवनानन्दं भूतेशं भूतनायकं भावनैकं भुजङ्गेशं तं वन्दे भवनाशनं। जनार्दनं जगन्नाथं जगज्जाड्यविनाशकं जमदग्निं परं ज्योतिस्तं वन्दे जलसायिनं। चतुर्भुजं चिदानन्दं मल्लचाणूरमर्दनं चराचरगुरुं देवं तं वन्दे चक्रपाणिनं। श्रियः करं श्रियोनाथं श्रीधरं श्रीवरप्रदं श्रीवत्सलधरं सौम्यं तं वन्दे श्रीसुरेश्वरं। योगेश्वरं यज्ञपतिं यशोदानन्तदायकं यमुनाजलकल्लोकं तं वन्दे यदुनायकं। शालिग्रामशिलाशुद्धं शङ्खचक्रोपशोभितं सुरासुरैः सदा सेव्यं तं वन्दे साधुवल्लभं। त्रिविक्रमं तपोमूर्तिं त्रिविधघौघनाशनं त्रिस्थलं तीर्थराजेन्द्रं तं वन्दे तुलसीप्रियम्। अनन्तमादिपुरुषम् अच्युतं च वरप्रदम् आनन्दं च सदानन्दं तं वन्दे चाघनाशनं। लीलया धृतभूभारं लोकसत्त्वैकवन्दितं लोकेश्वरं च श्रीकान्तं तं वन्दे लक्ष्मणप्रियं। हरिं च हरिणाक्षं च हरिनाथं हरप्रियं हलायुधसहायं च तं वन्दे हनुमत्प्रियं। हरिनाम कृता माला पवित्रा पापनाशिनी बलिराजेन्द्रेण चोक्तक्ता कण्ठे धार्या प्रयत्नतः। वात्सल्यादभयप्रदानसमया दातिर्निर्वापणा दौदार्यादघशोषणादगणित श्रेयः पदप्रापणात् सेव्यः श्रीपतिरेक एव जगताम् एते भवन् साक्षिणः प्रह्लादश्च विभीषणश्च करिराट् पाञ्चाल्यहल्या ध्रुवः। प्रह्लादास्ति यदीश्वरो वद हरिः सर्वत्र मे दर्शय स्तम्भे चैवमिति ब्रुवन्तमसुरं तत्राविरासीद्धरिः। वक्षस्तस्य विदारयन्निजनखै वत्सल्यमापादयत् नार्तत्राणपरायणः स भगवान् नारायणो मे गतिः। श्रीरामात्र विभीषणो यमनघो रक्षो भयादागतः सुग्रीवानय पालयेन मधुना पौलस्त्यमेवागतम् इत्युक्त्वा भयमस्य सर्वविदिदं यो राघवो दत्तवान् नार्तत्राणपरायणः स भगवान् नारायणो मे गतिः। नक्रग्रस्तपदं समुद्धतकरं ब्रह्मादयो भोसुराः पाल्यन्तामिति दीनवाक्यकरिणं देवेष्वशक्तेषु यः। मा भौषिरीति यस्य नक्रहनने चक्रायुधः श्रीधरः आर्तत्राणपरायणः स भगवान् नारायणो मे गतिः। भो कृष्णाच्युत भो कृपालय हरे भो पाण्डवानां सखे क्वासि क्वासि सुयोधनापदहृतां भो रक्ष मातुराम् इत्युक्तोक्षयवस्त्रसंभृततनुं यो पालय द्रौपदी आर्तत्राणपरायणः स भगवान् नारायणो मे गतिः। यत्पादाब्जनखोदकं त्रिजगतां पापौघविध्वंसनं यन्नामामृतपूरकं च पिबतां संसारसन्तारकं पाषाणोऽपि यदङ्घ्रिपद्मरजसा शापान्मुनिर्मोचित आर्तत्राणपरायणः स भगवान् नारायणो मे गतिः। पित्रा भ्रातरमुक्तमासनगतं चौतानपादिधृतो दृष्ट्वा तत्सममाररुक्षुरुघृतो मात्रावमानं गतः। यं गत्वा शरणं यदाप तपसा हेमाद्रिसिंहासन आर्तत्राणपरायणः स भगवान् नारायणो मे गतिः। आर्त्राविशष्णा शिथिलाश्च भीता घोरेषु च व्याधिषु वर्तमानः सङ्कीर्त्यं नारायणशब्दमात्रं विमुक्तदुःखा सुखिनो भवन्ति। हरिरुवाच प्रवक्ष्याम्यधुना एतद्वैष्णवं पञ्जरं शुभं नमो नमस्ते गोविन्द चक्रं गृह्य सुदर्शनं प्राप्यां रक्षस्व मा विष्णो त्वामहं शरणं गतः। गदां कौमोदकीं गृह्ण पद्मनाभ नमोस्तते याम्या रक्षस्व मा विष्णो त्वामहं शरणं गतः। हलमादाय सौनन्दे नमस्ते पुरुषोत्तमा प्रतीच्यां रक्ष मा विष्णो त्वामहं शरणं गतः। मुसलं शातनं गृह्य पुण्डरीकाक्ष रक्ष माम् उत्तरस्यां जगन्नाथ भवन्तं शरणं गतः। खड्गमादाय चर्माथ अस्त्रशस्त्रादिकं हरे। नमस्ते रक्ष रक्षोघ्न एशान्यां शरणं गतः। पाञ्चजन्यं महाशङ्ख मनुघोषं च पङ्कजं प्रगृह्य रक्ष मां विष्णो आग्नेयां रक्ष शूकर। चन्द्रसूर्यं समागृह्य खड्गं चान्द्रमसं तथा नैऋत्यां मा च रक्षस्व दिव्यमूर्ते नृकेसरिन्। वैजयन्तीं सम्प्रगृह्य श्रीवत्सं कण्ठभूषणं वायव्यां रक्ष मा देव हयग्रीव नमोऽस्तु ते। वैनतेयं समारुह्य त्वन्तरिक्षे जनार्दन मां रक्षस्वाजित सदा नमस्तेऽस्त्वपराजित। विशालाक्षं समारुह्य रक्ष मां त्वं रसातले। अकूपार नमस्तुभ्यं महामीन नमोऽस्तु ते। करशीर्षाद्यङ्गुलीषु सत्यं त्वं बाहुपञ्जरं कृत्वा रक्षस्व मां विष्णो नमस्ते पुरुषोत्तम। एकदुक्तं शङ्कराय वैष्णवं पञ्जरं महत् पुरा रक्षार्थमीशान्यः कान्त्ययन्या वृषध्वज। नासायामास सायेन चामरान्महिषासुरं दानवं रक्तबीजं च अन्याश्च सुरकण्टकान्। एतज्जपञ्जरो भक्त्या शत्रून् विजयते सदा।